ॐ नमो भगवते वासुदेवाय। नवमः स्कन्धः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच। शर्यातिर्मानवो राजा ब्रह्मिष्ठः स बभूवः। यो वा अंगिरसां सत्रे द्वितीयमः ऊचिवान्। सुकन्या नाम तस्यासीत् कन्या कमललोचना। तया सार्धं वनगतो ह्यगमच्यवनाश्रमम्। सा सखीभिः परिवृता विचिन्वत्यङ्घ्रिपान् वने। वल्मीकरन्ध्रे ददृशे खद्योते इव ज्योतिषि। ते चैव चोदिता बाला ज्योतिषि कण्टकेन वै। अविध्यन्मुग्धभावेन शुश्रावासृक्ततो बहु। सकृन्मूत्रनिरोधोऽभूत् सैनिकानां च तत्क्षणात्। राजर्षिस्तमुपालक्ष्य पुरुषान् विस्मितो ब्रवीत्। अप्यभद्रं न युष्माभिर्भार्गवस्य विचेष्टितं। व्यक्तं केनापि नस्तस्य कृतमाश्रमदूषणम्। सुकन्या प्राह पितरं भीता किञ्चित् कृतं मया। द्वे ज्योतिषी अजानन्त्या निर्भिन्ने कण्टकेन वै। दुहितुस्तद्वचः श्रुत्वा शर्यातिर्जातसाध्वसः। मुनिं प्रसादयामास वल्मीकान्तर्हितं शनैः। तदभिप्रायमाज्ञाय प्रादाद्दुहितरं मुनेः। कृच्छ्रान्मुक्तस्तमामन्त्र्य पुरं प्रायात् समाहितः। सुकन्या च्यवनं प्राप्य पतिं परमकोपनं। प्रीणयामास चित्तज्ञा अप्रमत्तानुवृत्तिभिः। कस्यचित्त्वथ कालस्य न सत्या वाश्रमागतौ। तौ पूजयित्वा प्रोवाच वयो मे दत्तमीश्वरौ। ग्रहं ग्रहीष्ये सोमस्य यज्ञे वामप्यसोमपोः। क्रियतामेव यो रूपं प्रमदानां यदीप्सितम्। बाढमित्युचतुर्विप्रमभिनन्द्यभिषक्तमौ। निमज्जतां भवानस्मिन् ह्रदे सिद्धविनिर्मिते। इत्युक्त्वा जरया ग्रस्त देहो धमनिसन्ततः। ह्रदं प्रवेशितोऽस्विभ्यां वलीपलितविप्रियः। पुरुषास्त्रय उत्तस्थुरपीच्या प्रियाः। पद्मस्रजः कुण्डलिनस्तुल्यरूपाः सुवाससः। तान् निरीक्ष्य वरारोहा सरूपान् सूर्यवर्चसः। अजानति पतिं साध्वी अश्विनौ शरणं ययौ। दर्शयित्वा पतिं तस्यै पातिव्रत्येन तोषितौ। ऋषिमामन्त्र्य ययतुर्विमानेन त्रिविष्टपम्। यक्ष्यमाणोऽथ शर्यातिश्च्यवनस्याश्रमं गतः। ददर्श दुहितुः पार्श्वे पुरुषं सूर्यवर्चसाम्। राजा दुहितरं प्राह कृतपादाभिवन्दनाम्। आशिषश्चाप्रयुञ्जानो नातिप्रीतमना इव। चिकीर्षितं ते किमिदं पतिस्त्वया। प्रलम्भितो लोकनमस्कृतो मुनिः। यत्त्वं जराग्रस्तमसत्यसम्मतं
विहाय जारं भजसे मुमध्वगम् कथं मतेस्तेव गतान्यथा सतां कुलप्रसूते कुलदूषणं त्विदं बिभर्षि जारं यदपत्रपाकुलं पितुश्च भर्तुश्च नयस्य धस्तमः एवं ब्रुवाणं पितरं स्मयमाना शुचिस्मिता उवाच तात जामाता तवैष भृगुनन्दनः सशंस पित्रे तत्सर्वं वयोरूपाभिलम्भनं विस्मितः परमप्रीतस्तनयां परिसस्वजे सोमेन याजयन् वीरं ग्रहं सोमस्य चाग्रहीत् असोमपोरप्यश्विनोश्च्यवनः स्वेन तेजसा हन्तुं तमाददे वज्रं सद्यो मन्युरमर्षितः स वज्रं स्तम्भयामास भुजमिन्द्रस्य भार्गवः अन्वजानस्ततः सर्वे ग्रहं सोमस्य चाश्विनोः भिषजाविति यत्पूर्वं सोमाहुत्या बहिष्कृतौ उत्तानबर्हिरानर्तो भूरिशेण इति त्रयः शर्यातेरभवन् पुत्रा आनर्ताद्रेवतोऽभवत् सोऽन्तः समुद्रे नगरीं विनिर्माय कुशस्थलीम् आस्थितो भुङ्क्तविषयान् नरतादिनरिन्दम तस्य पुत्रशतं जज्ञे ककुद्मिज्येष्ठमुत्तमं ककुद्मिरेवतीं कन्यां स्वामादाय विभुं गतः कन्यावरं परिप्रष्टुं ब्रह्मलोकमपावृतम् आवर्तमाने गान्धर्वे स्थितो लब्धक्षणः क्षणं तदन्त आद्यमानम्य स्वाभिप्रायं न्यवेदयत् तच्छ्रुत्वा भगवान् ब्रह्मा प्रहस्य तमुवाचः अहो राजन्निरुद्धास्ते कालेन हृदि ये कृताः तत्पुत्रपौत्रनप्तॄणां गोत्राणि च न शृण्महे कालोऽभियातस्तृणव चतुर्युगविकल्पितः तद्गच्छ देवदेवांसो बलदेवो महाबलः कन्यारत्नमिदं राजन् नररत्नाय धेहि भोः भुवो भारावताराय भगवान् भूतभावनः अवतीर्णो निजांसेन पुण्यश्रवणकीर्तनः इत्यादिष्टोऽभिवन्द्याजं नृपः स्वपुरमागतः त्यक्तं पुण्यजनत्रासात् भ्रातृभिर्दिक्ष्वस्थितैः सुतां दत्त्वा नवद्याङ्गीं बलाय बलशालिने बदर्याख्यं गतो राजा तप्तुं नारायणाश्रमम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।